ओम श्रीमात्रे नमः। धनु पौष्पम मौर्वी, धनु पौष्पम मौर्वी, मधुकरमयी पंचविसिकाः, मधुकरमयी पंचविसिकाः। वसन्तः सामन्तो, वसन्तः सामन्तो, मलयमरुदायो धनरतः, मलयमरुदायो धनरतः। तदाप्येकः सर्वं, तदाप्येकः सर्वं, हिमगिरिसुते कामपि कृपां, हिमगिरिसुते कामपि कृपाम्। अपाङ्गात्ते लब्ध्वा, अपाङ्गात्ते लब्ध्वा, जगदिदमनङ्गो विजयते, जगदिदमनङ्गो विजयते। धनु पौष्पं मौर्वी, मधुकरमयी पंचविसिकाः। वसन्तः सामन्तो, मलयमरुदायो धनरतः। तदाप्येकः सर्वं, हिमगिरिसुते कामपि कृपा। अपाङ्गात्ते लब्ध्वा, जगदिदमनङ्गो विजयते। ओम श्रीमात्रे नमः।